Hello, hi to everyone. I welcome you all to my channel Mantro, Daily Mantras for Everyone. Today I am here with Krishna Astakam, also known as Krishna Kripa Kataksha Stotram. So let's start. भजे ब्रजैकमण्डनं समस्तपापखण्डनं भजे ब्रजैकमण्डनं समस्तपापखण्डनं सुभक्तचित्तरञ्जनं सदैव नन्दनन्दनं सुभक्तचित्तरञ्जनं सदैव नन्दनन्दनं सुपिच्छगुच्छमस्तकं सुनादवेणुहस्तकं सुपिच्छगुच्छमस्तकं सुनादवेणुहस्तकम् अनङ्गरङ्गसागरं नमामि कृष्णनागरम् अनङ्गरङ्गसागरं नमामि कृष्णनागरं नमामि कृष्णनागरं नमामि कृष्णनागरम् मनोजगर्वमोचनं विशाललोललोचनं मनोजगर्वमोचनं विशाललोललोचनं विधूतगोपशोचनं नमामि पद्मलोचनं विधूतगोपशोचनं नमामि पद्मलोचनं करारविन्दभूधरं स्मितावलोकसुन्दरं करारविन्दभूधरं स्मितावलोकसुन्दरं महेन्द्रमानदारुणं नमामि कृष्णवारुणं महेन्द्रमानदारुणं नमामि कृष्णवारुणं नमामि कृष्णवारुणं नमामि कृष्णवारुणम् कदम्बसूनुकुण्डलं सुचारुगण्डमण्डलं कदम्बसूनुकुण्डलं सुचारुगण्डमण्डलं ब्रजाङ्गनेकवल्लभं नमामि कृष्णदुर्लभं ब्रजाङ्गनेकवल्लभं नमामि कृष्णदुर्लभं यशोदया समोदया सगोपया सनन्दया यशोदया समोदया सगोपया सनन्दया युतं सुखैकदायकं नमामि गोपनायकं युतं सुखैकदायकं नमामि गोपनायकं नमामि गोपनायकं नमामि गोपनायकम् सदैव पादपङ्कजं मदीयमानसे निजं सदैव पादपङ्कजं मदीयमानसे निजं दधानुमुत्तमालकं नमामि नन्दबालकं दधानुमुत्तमालकं नमामि नन्दबालकं समस्तदोषशोषणं समस्तलोकपोषणं समस्तदोषशोषणं समस्तलोकपोषणं समस्तगोपमानसं नमामि नन्दलालसं समस्तगोपमानसं नमामि नन्दलालसं नमामि नन्दलालसं नमामि नन्दलालसम् भुवो हरावतारकं भवाब्धिकर्णधारकं भुवो हरावतारकं भवाब्धिकर्णधारकं यशोमती किशोरकं नमामि चित्तचोरकं यशोमती किशोरकं नमामि चित्तचोरकं दृगन्तकान्तभङ्गिनं सदा सदालिसङ्गिनं दृगन्तकान्तभङ्गिनं सदा सदालिसङ्गिनं दिने दिने नवं नवं नमामि नन्दसम्भवं दिने दिने नवं नवं नमामि नन्दसम्भवं नमामि नन्दसम्भवं नमामि नन्दसम्भवम् गुणाकरं सुखाकरं कृपाकरं कृपापरं गुणाकरं सुखाकरं कृपाकरं कृपापरं सुहृदसन्निकन्दनं नमामि गोपनन्दनं सुहृदसन्निकन्दनं नमामि गोपनन्दनं नवीन गोपनागरं नवीन केलिलं पटं नवीन गोपनागरं नवीन केलिलं पटं नमामि मेघसुन्दरं तडित्प्रभालसत्पटं नमामि मेघसुन्दरं तडित्प्रभालसत्पटं तडित्प्रभालसत्पटं तडित्प्रभालसत्पटम् समस्तगोपमोहनं हृदम्बुजैकमोदनं समस्तगोपमोहनं हृदम्बुजैकमोदनं
नमामि कुञ्जमध्यगं प्रसन्नभानुशोभनं नमामि कुञ्जमध्यगं प्रसन्नभानुशोभनं निकामकामदायकं दृगन्तचारुसायकं निकामकामदायकं दृगन्तचारुसायकं रसालवेणुगायकं नमामि कुञ्जनायकं रसालवेणुगायकं नमामि कुञ्जनायकं नमामि कुञ्जनायकं नमामि कुञ्जनायकम् विदग्धगोपिकामनो मनोज्ञतल्पशायिनं विदग्धगोपिकामनो मनोज्ञतल्पशायिनं नमामि कुञ्जकानने प्रविद्धवह्निपायिनं नमामि कुञ्जकानने प्रविद्धवह्निपायिनं किशोरकान्तिरञ्जितं त्रिगञ्जनं सुशोभितं किशोरकान्तिरञ्जितं त्रिगञ्जनं सुशोभितं गजेन्द्रमोक्षकारिणं नमामि श्रीविहारिणं गजेन्द्रमोक्षकारिणं नमामि श्रीविहारिणं नमामि श्रीविहारिणं नमामि श्रीविहारिणम् यदा तदा यथा तथा तथैव कृष्ण सत्कथा यदा तदा यथा तथा तथैव कृष्ण सत्कथा मया सदैव गीयतां तथा कृपा विधीयतां मया सदैव गीयतां तथा कृपा विधीयतां प्रमाणितं स्तवं द्वयं पठन्ति प्रातरुत्थितः प्रमाणितं स्तवं द्वयं पठन्ति प्रातरुत्थितः त एव नन्दनन्दनं मिलन्ति भावसंस्थितः त एव नन्दनन्दनं मिलन्ति भावसंस्थितः मिलन्ति भावसंस्थितः मिलन्ति भावसंस्थितः। If you have liked this video, please do subscribe.